अथात्र एवं नामार्थनिरूपणे पञ्चप्रातिपदिकार्थः इत्याद्युक्तम् अनुकरण अनुकार्यशब्दयोः ज्ञानं तत्र भेदाभेदपक्षः तत्र तत्र ज्ञापकं भूसत्तायाम् इत्यत्र विद्यमानस्य भू इत्यस्य साधुत्वं परिनिष्ठितत्वम् इत्याद्युक्तं भवति. तदनन्तरं वृत्तिनिरूपणं क्रियते. वृत्ति न शक्त्यादिवृत्तिः. तत्र वृत्तिशब्देन समासादिवृत्तिनिरूपणम् इति अत्र प्रकरणम् उच्यते. समासादिवृत्तिनिरूपणम् इति तत्र कृत्तथितसमासैकशेष सनाद्यन्तधातुरूपाः पञ्चवृत्तयः इत्युच्यते. कौमुद्यादौ अस्माभिः पठितं. तत्र कृत्तथितसमासैकशेष सनाद्यन्तधातुरूपाः पञ्चवृत्तयः इति. प्रथमं तावत् वृत्तिशब्दस्य को अर्थः अत्र इति चेत् अत्रत्य वृत्तिशब्दस्य अन्यपदार्थबोधकत्वं. तत्र विद्यमानपदापेक्षया इतर अर्थबोधकत्वम् अन्यार्थबोधकत्वं वृत्तित्वं. तत्र तदनन्तरं वृत्त्यर्थवाचकत्वं विग्रहस्य वर्तते. वृत्त्यर्थबोधकत्वं विग्रहस्य वर्तते. परार्थाभिधानं वृत्तिः इत्युच्यते. परार्थ अभिधानं वृत्तिः. परस्य अर्थस्य अभिधानं. परस्य अर्थस्य अभिधानम् इत्युक्तौ विग्रहवाक्ये यद्यद् पदं श्रूयते ततो भिन्नस्य अर्थस्य. विग्रहवाक्ये पदद्वयं श्रूयते अथवा बहवः पदाः श्रूयन्ते द्वन्द्वादौ. तत्र तत्तद् पदवाच्यः यः अर्थः तस्मात् भिन्नस्य अन्यस्य अर्थस्य बोधकत्वं वृत्तित्वं. तत्र वृत्त्यर्थ अवबोधकं वाक्यं विग्रहः इत्युच्यते. वृत्त्यर्थ अवबोधकं वाक्यं विग्रहः. राज्ञः पुरुषः इति विग्रहवाच्यं वाक्यं. तस्य विग्रहवाक्येन कीदृशः अर्थः सिद्ध्यति? राजसम्बन्धिपुरुषः इत्यर्थः सिद्ध्यति. एवं वृत्त्यर्थ अवबोधकं वाक्यं विग्रहः. वृत्तयः कृत् तथित समास एकशेष सनाद्यन्तधातवः पञ्चवृत्तयः इत्युक्तम्. तत्र कृत् तथितः च प्रत्ययौ. अतः कृदन्तस्य तथितान्तस्य च ग्रहणं. कृदन्तस्य तथितान्तस्य च ग्रहणं. तत्र उदाहरणं कृदन्तस्य उदाहरणं कर्तुं योग्यं कर्तव्यम् अथवा करणीयम् अथवा कार्यं. कर्तुं योग्यम् इति तत्र विग्रहः. वृत्त्यर्थावबोधकं वाक्यं विग्रहः. कर्तुं योग्यम् इति विग्रहः. तस्मिन् अर्थे रूपद्वयं भवति. कर्तुं योग्यं कर्तव्यं तत्र तव्यप्रत्ययः. करणीयम् अनीयर प्रत्ययः. कार्यं ण्यत् प्रत्ययः. एवं ण्यत् अनीयर तव्य इत्यादि कृत्प्रत्ययाः. तादृशकृदन्तं कर्तव्यं करणीयं कार्यम् इत्यादि कृदन्तवृत्तिः. तत्र कार्यम् इति कृदन्तस्य को अर्थः? कर्तुं योग्यम् इत्यर्थः. अतः वृत्त्यर्थावबोधकं वाक्यं विग्रहः. एवं सर्वत्रापि वर्तव्यम्. तथितान्तस्य उदाहरणं दशरथस्य अपत्यं पुमान् दाशरथिः. तत्र अत इञ इति सूत्रेण इञ्प्रत्ययः. दाशरथिः इति तथितान्तत्वं. तथितप्रत्ययान्तत्वम् इञ्प्रत्ययान्तत्वं. तत्र विग्रहवाक्यं दशरथस्य अपत्यं पुमान् इति. वृत्त्यर्थ अवबोधकत्वं तत्र वर्तते. दशरथस्य अपत्यं पुमान् दाशरथी. पर्वतस्य अपत्यं पुमान्
आपत्यं स्त्री पार्वती व्याकरणम् अधीते वेत्ति वा वैयाकरणाः इत्यादि तद्धितान्तस्य उदाहरणानि. समासः राज्ञः पुरुषः राजपुरुषः. राजपुरुषः इति वृत्तिः. राज्ञः पुरुषः इति तत्र विग्रहवाक्यं. राजसम्बन्धिपुरुषः इत्यर्थः. तदेव तत्र अन्यार्थत्वं. राज्ञः इत्यस्य केवलं राज्ञः पुरुषः इत्यस्य केवलं पुरुषः पदार्थः. परन्तु राज्ञः पुरुषः राजपुरुषः इत्युक्तौ राजसम्बन्धिपुरुषः इति अर्थस्य ज्ञानं भवति इति. कृतथितसमास एकशेषः माता च पिता च पितरौ इत्यादि. सनाद्यन्तधातुरूपाः. सनाद्यन्तधातुरूपाः सन्नन्तम् इच्छार्थे सन् विधीयते. तादृशं रूपं सन्नन्तम्. सन्नन्तस्य उदाहरणं पठितुमिच्छति पिपठिष्यति इत्यादि. सनादि इति आदिशब्देन क्यच् सुपात्मनः क्यच् इति सूत्रेण क्यच् प्रत्ययः. पुत्रमात्मनः इच्छति पुत्रीयति इति. सः कश्चित् गच्छति तं प्रेरयति गमयति इति निजन्तस्य उदाहरणम्. एवं निजन्तं सन्नन्तं क्यजन्तम् इत्यादयः सनाद्यन्ताः भवन्ति. तत्र सनाद्यन्ता धातवः इति सूत्रेण तत्र धातुत्वमपि वर्तते. तेषामपि अत्र वृत्तौ अन्तर्भवः. तथा च कृत्तथित समास एकशेष सनाद्यन्तधातुरूपाः पञ्चवृत्तयः भवन्ति. वृत्त्यर्थबोधकत्वं विग्रहवाक्यस्य वर्तते इत्यादिकं सर्वम् अस्माभिः पठितमेव वर्तते. तत्र समासादिवृत्तिः इत्युक्त्वा समासस्यैव अत्र प्राधान्येन विवरणं क्रियते. तथापि सर्वेषामेव ज्ञानम् आवश्यकम् इत्युक्त्वा मया एतावत् उक्तम्. समासादिवृत्त्यर्थनिरूपणम्. अथ समासादिवृत्त्यर्थः. वृत्तिर्द्विधा जहस्वर्था अजहस्वर्था च. अवयवार्थनिरपेक्षत्वे सति समुदायार्थबोधिकत्वं जहस्वार्थत्वम्. अवयवार्थसंवलित समुदायार्थबोधिकत्वम् अजहस्वार्थत्वम्. रथन्तरं सामवेदः शुश्रूषा सेवा इति पूर्वस्य उदाहरणम्. राजपुरुषः इत्यादौ अन्त्यस्य. अथ समासादिवृत्त्यर्थः निरूप्यते इति शेषः. समासादिवृत्त्यर्थः निरूप्यते. तत्र अर्थाश्रयणेन वृत्तेः द्विविधत्वं प्रतिपाद्यते. अर्थाश्रयणेन पूर्वं शब्दाश्रयणेन अस्माभिः उक्तम्. अर्थाश्रयणेन वृत्तेः द्वैविध्यं प्रतिपाद्यते. जहस्वार्था अजहस्वार्था च. जहस्वार्था अवयवार्थनिरपेक्षत्वे सति समुदायार्थबोधिकत्वं जहस्वार्थत्वं. वृत्तिः जहस्वार्था वृत्तिः इति स्त्रीलिङ्गः. अतः उच्यते समुदायार्थबोधिकत्वं जहस्वार्थत्वम् इति. तस्य अयमर्थः. जहस्वार्थ जहति स्वानि पदानि अर्थः यासु सा जहस्वार्था. जहति परित्यजन्ति. पद स्वानि स्वशब्दस्य पदम् अर्थः. स्वानि तस्य अर्थः पदानि. यासु वृत्तिषु पदानि स्वकीयम् अर्थं त्यजन्ति. तत्र जहस्वार्था इति. जहस्वार्था तत्र
പദാനി തത്ര വർത്തമാനാനി പദാനി സ്വാർത്ഥം സ്വസ്യ ബോധകം അർത്ഥം ത്യജതി താദൃശ അർത്ഥ ഏവ ഏവം വിഗ്രഹവാക്യേന സിദ്ധഃ അർത്ഥ ഏവ അത്ര ഉച്യത്തെ അവയവാർത്ഥ നിരപേക്ഷത്വേ. അവയവാർത്ഥം അർത്ഥം ത്യജതി പദാനി സ്വകീയം അർത്ഥം ത്യജതി അതഃ ഉച്യത്തെ അവയവാർത്ഥ നിരപേക്ഷത്വേ സതി. അവയവാർത്ഥസ്യ അപേക്ഷ നാസ്തി. അവയവാർത്ഥഃ ന അംഗീക്രിയത്തെ. അവയവാർത്ഥസ്യ സ്വീകാര ഏവ തത്ര നാസ്തി. അവയവാർത്ഥ നിരപേക്ഷത്വേ സതി സമുദായാർത്ഥ ബോധികാത്വം. സമുദായാർത്ഥ ഏവ ഗൃഹ്യത്തെ. തഥാ ച യസ്യാം വൃത്തൗ അവയവാർത്ഥഃ ന സ്വീക്രിയത്തെ സമുദായസ്യ അർത്ഥ ഏവ സ്വീക്രിയത്തെ. അവയവാർത്ഥം പരിത്യജ്യ അവയവാർത്ഥം അനംഗീകൃത്യ സമുദായസ്യ അർത്ഥ ഏവ യത്ര സ്വീക്രിയത്തെ തത്ര ജഹസ്വാർത്ഥാത്. ജഹത് ജഹതി പരിത്യജതി അവയവാർത്ഥസ്യ പരിത്യാഗാത് ജഹസ്വാർത്ഥ ഇത്യുച്യത്തെ. അവയവാർത്ഥ നിരപേക്ഷത്വേ സതി സമുദായാർത്ഥ ബോധികാത്വം ജഹസ്വാർത്ഥാത്വം. അവയവ തത്ര ഉദാഹരണം രഥന്തരം തസ്യ അർത്ഥഃ ഉക്തഃ സാമവേദഃ ഇതി. സാമവേദ മന്ത്രഃ രഥന്തരം. ശുശ്രൂഷ തസ്യ അർത്ഥഃ ഉക്തഃ സേവ ഇതി. തഥാ ച സാമവേദമന്ത്രബോധനായ രഥന്തര ശബ്ദഃ പ്രയുജ്യത്തെ. തദ്വത് സേവാബോധനായ ശുശ്രൂഷാ ശബ്ദശ്ച ഉച്യത്തെ. തത്ര രഥന്തര ശബ്ദഃ ശുശ്രൂഷാ ശബ്ദശ്ച ജഹസ്വാർത്ഥ. തത്ര ഉഭയത്രാപി ജഹസ്വാർത്ഥ വൃത്തിഃ ഇതി. കുതഃ തത്ര ജഹസ്വാർത്ഥ വൃത്തിഃ ഇത്യുച്യത്തെ. രഥന്തര ശബ്ദശ്രവണേ ച രഥേന തരതി ഇതി വിഗ്രഹസ്യ പ്രതീതിഃ സ്യാത്. രഥേന തരതി ഇത്യർത്ഥേ തൃതരണേ ഇതി ധാതോഃ ഖച്ച് പ്രത്യയേ മുമാഗമേ രഥന്തര ഇതി രൂപം സിദ്ധ്യതി. രഥേന തരതി ഇതി വിഗ്രഹേ രഥശബ്ദേ ഉപപദേ തൃധാതോഃ ഖച്ച് പ്രത്യയേ മുമാഗമേ ച രഥന്തര ഇതി ശബ്ദസ്യ സിദ്ധിഃ ഭവതി. തത്ര ച രഥിക ഇതി തസ്യ അർത്ഥഃ ച രഥേന തരതി രഥികഃ ഇതി അർത്ഥഃ ച സിദ്ധ്യതി. പരന്തു സാമവേദമന്ത്രം ഇത്യർത്ഥസ്വീകാരേ ഏതാദൃശ വിഗ്രഹവാക്യഃ തത്ര നാസ്തി. ഏതാദൃശ അവയവാർത്ഥപ്രതീതിഃ തത്ര നാസ്തി. അവയവാർത്ഥപ്രതീതിഃ ന സ്വീക്രിയത്തെ അതഃ തസ്യ ജഹസ്വാർത്ഥാത്വം ഇതി. തദ്വത് ശുശ്രൂഷ ഇത്യത്രാപി ശ്രോതുമിച്ഛ ശുശ്രൂഷ ഇതി അവയവാർത്ഥഃ വക്തും ശക്യത്തെ. പരന്തു സേവ ഇത്യർത്ഥസ്വീകാരേ താദൃശ വ്യുൽപത്തിഃ ന സ്വീക്രിയത്തെ. താദൃശ അവയവാർത്ഥഃ ന സ്വീക്രിയത്തെ. കേവലം രൂഢിത്വേന രൂഢി ഇതി പശ്ചാത് വക്ഷ്യതി രൂഢിത്വേനൈവ സ്വീക്രിയത്തെ. തഥാ ച അവയവാർത്ഥ പരിത്യാഗേന സമുദായസ്യ അർത്ഥഃ യത്ര സ്വീക്രിയത്തെ തത്ര ജഹസ്വാർത്ഥാത്വം. രഥന്തരമിത്യത്ര രഥേന തരതി ഇതി അവയവാർത്ഥഃ ന സ്വീക്രിയത്തെ. സാമവേദമന്ത്ര ഇത്യവ അർത്ഥഃ. ശുശ്രൂഷ ഇത്യത്ര ശ്രോതുമിച്ഛ ഇതി അവയവാർത്ഥഃ ന സ്വീക്രിയത്തെ അപിതു സേവ ഇത്യവാർത്ഥഃ സ്വീക്രിയത്തെ. അതഃ തത്ര ഉഭയത്രാപി ജഹസ്വാർത്ഥ സ്വാർത്ഥത്യാഗാത് ജഹസ്വാർത്ഥ ഇത്യുച്യത്തെ. തത്ര മതാന്തരമപി വർത്തതെ. ഏതാദൃശ അർത്ഥസ്വീകാരേ രഥന്തരം സാമവേദമന്ത്രഃ ഇത്യർത്ഥസ്വീകാരേ ഏവ വിഗ്രഹവാക്യം നാസ്തി. വിഗ്രഹവാക്യസ്യ അർത്ഥഃ ന സ്വീക്രിയത്തെ. തദ്വത് ശുശ്രൂഷ ഇത്യേതത് സേവ ഇത്യർത്ഥേ വിഗ്രഹവാക്യം ന സ്വീക്രിയത്തെ. കഥാചിദേവം പ്രയോഗः വർത്തते. മമ ശുശ്രൂഷ ജായते ഇത്യാദികം പുരാണാദിഷു സർവത്ര അപി ശ്രൂയते. ശുശ്രൂഷ മാം ബാധते.
तत्र शुश्रूषा इत्यस्य को अर्थः श्रोतुम् इच्छा इत्येव अर्थः। भवान् वदतु शुश्रूषा मां वदते इत्युक्तौ तु कः अर्थः? श्रोतुम् इच्छा इत्येव अर्थः। अतः कदाचित् अर्थान्तरे तादृश अर्थोऽपि स्यात्। किञ्च अन्यदपि उच्यते, यद्यपि एतादृशशब्देषु एवं जहल्स्वार्था वृत्तिः यत्र तादृशेषु शब्देषु अपि यत्र विग्रहवाक्यं नास्ति इत्युच्यते तादृशेषु अपि शब्देषु यत्किञ्चित् विग्रहवाक्यं वक्तव्यं, यद्यपि अर्थयोग्यता नास्ति तथापि यत्किञ्चित् विग्रहवाक्यं वक्तव्यम् इति च मतं वर्तते। तस्मिन् मते यद्यपि अर्थयोग्यता नास्ति तथापि रथेन तरति इत्यादि विग्रहो वक्तव्यः। शब्दस्य वृत्तिसहितस्य शब्दस्य श्रवणे यद्यपि अर्थेन योग्यता नास्ति तथापि विग्रहवाक्यो वक्तव्यः इत्यपि पक्षः वर्तते। तस्मिन् पक्षे तत्र विग्रहोऽपि स्यात् इति। अत्र तु न उक्तं, तत्र कुत्रचित् एवमपि उच्यते, तस्यापि ज्ञानम् आवश्यकम्। रथान्तरं सामवेदः शुश्रूषा सेवा इति। अतः अवयवार्थसंवलितसमुदायार्थबोधिकात्वम् अजहल्स्वार्थत्वम् इदं सर्वम् अस्माभिः तत्र शक्तिप्रकरणे पठितमेव, पुनरुक्तिरेवायम्। അവയവാർത്ഥ സംവലിത സമുദായാർത്ഥബോധികാത്വം. അവയവാർത്ഥ സംവലിതം അവയവാർത്ഥേന സഹ യത്ര സമുദായസ്യ അർത്ഥവത്വം ബോധ്യത്തെ തത്ര അജഹസ്വാർത്ഥ. അജഹസ്വാർത്ഥ ജഹൽസ്വാർത്ഥായാः അർത്ഥമുക്തം ജഹന്തി സ്വാനി പദാനി അർത്ഥം ഇതി. ജഹൽസ്വാർത്ഥ न जहल्स्वार्थ, जहल्स्वार्थ न भवति इति अजहल्स्वार्थ. स्वार्थं न त्यजति. अवयवेषु विग्रहवाक्येषु यः अर्थः विद्यते तेषां त्यागः नास्ति. त्यागः नास्ति इत्यतः एव स्वार्थसंवलित समुदायार्थत्वम्. अवयवार्थ संवलित अवयवार्थसहित समुदायार्थत्वम् अजहल्स्वार्थत्वम् इति. അവയവാർത്ഥേന സഹിതം സമുദായാർത്ഥത്വം എത്ര സ്വീക്രിയത്തെ തത്ര അജഹൽസ്വാർത്ഥത്വം. തത്ര അവയവാർത്ഥസ്യ ത്യാഗः നാസ്തി ഇത്യർത്ഥः. അവയവാർത്ഥ സംവലിത സമുദായാർത്ഥബോധികാത്വം അജഹൽസ്വാർത്ഥത്വം. തസ്യ ഉദാഹരണം രാജപുരുഷः इति अन्त्यस्य अस्य उदाहरणम्. राज्ञः पुरुषः राजपुरुषः इत्युच्यते. तत्र राजसम्बन्धिपुरुषः राज्ञः इति षष्ट्यन्तस्य सम्बन्धसामान्यम् अर्थः. सम्बन्धसामान्यम् अर्थः स्वस्वाम्यभावादिः तत्र अर्थः. तेन सहितः पुरुषशब्दस्य पुरुष इत्यर्थः. तयोः विग्रहवाक्ये विद्यमानयोः पदयोः अर्थं स्वीकृत्य तेन सहितः समुदायार्थः स्वीक्रियते. अत एव राजसम्बन्धी पुरुषः. राजा स्वामी भवति, पुरुषः स्वं भवति इत्यादिरीत्या राजसम्बन्धी पुरुषः इति तत्र सम्बन्धस्य स्वस्वामीभूतस्य सम्बन्धस्य ग्रहणं तत्र भवति. कुतः? अवयवार्थ संवलित समुदायार्थ स्वीकारात्. यदि अवयवार्थस्य तत्र ग्रहणं नास्ति तर्हि राजसम्बन्धी इत्यर्थः न सिद्ध्यति. राज्ञः इति षष्ट्यन्तस्य अर्थः भवति राजसम्बन्धी इति. यदि राज्ञः इति षष्ट्यन्तस्य अर्थः न स्वीक्रियते तर्हि एतादृश समुदायार्थः न सिद्ध्यति. अतः अवयवार्थ संवलित समुदायार्थः राजपुरुषः इत्यादि समासे स्वीक्रियते इति तस्य अजहल्स्वार्थत्वम्. समासादि पञ्चसु विशिष्टे एव शक्तिर् न तु अवयवे. रथान्तरं सप्तपर्णः शुश्रूषा इत्यादौ अवयवार्थानुभव अभावात्.
अत एव भाष्ये व्यपेक्षापक्षम् उद्भाव्य अथैतस्मिन् व्यपेक्षायां सामर्थ्ये यो असाव ഏകാർത്ഥീഭാവകൃതോ വിശേഷഃ സ വക്തവ്യഃ ഇത്യുക്തം. ധവഖദിരൗ നിഷ്കൗശാംബിഃ ഗോരഥഃ ഘൃതഖഡഃ ഗുഡധാനാഃ കേശചൂഡഃ സ്വർണാലങ്കാരഃ ദ്വിദശാഃ സപ്തപർണ ഇത്യാദൗ സാഹിത്യ ക്രാന്ത യുക്ത പൂർണ്ണ മിശ്ര സംഘാത വികാര സുച്ച് പ്രത്യയലോപ വീപ്സാദ്യർത്ഥാഃ വാചനികാഃ വാച്യാഃ ഇതി തദ്ഭാഷ്യാശയഃ. അത്ര സമാസ അത്ര ഇദാനീം കിമുക്തം രഥന്തരം ശുശ്രൂഷ ഇത്യാദൗ അവയവാർത്ഥഃ ന സ്വീക്രിയത്തെ ഇത്യുക്തം. രാജ്ഞഃ പുരുഷഃ ഇത്യത്ര തു അജഹൽസ്വാർത്ഥാവൃത്തിഃ ഇത്യതഃ അവയവാർത്ഥ സംവലിത ഏവ ഭവതി ഇത്യുക്തം. एवं च अवयवार्थ संवलितत्वं तर्हि तत्र राज्ञः इति शब्दस्य पुरुषः इति शब्दस्य च प्रत्येकं प्रत्येकम् अर्थवत्वं स्यात्. तयोरपि बोधः स्यात्. तथा च समुदायार्थत्वमेव समासस्य वृत्तेः समुदायार्थत्वमेव इत्यर्थः न सिद्ध्यति. अवयवानामपि तत्र अर्थप्रतीतिः स्यात्. अतः उच्यते समासादि पञ्चस्वपि वृत्तिषु विशिष्टे एव शक्तिः. शक्तिः तु विशिष्टे एव. यद्यपि अवयवार्थसंवलितः समुदायार्थः स्वीक्रियते तथापि शक्तिः कुत्रैव समुदायार्थे एव शक्तिः इति. समुदायार्थे शक्तिः न तु अवयवे न तु अवयवे. रथन्तरं सप्तवर्णः शुश्रूषा इत्यादौ उक्त एव अर्थः. तत्र अवयवार्थ अनुभव अभावात् कुत्र सामवेदमन्त्रः भवति यदि रथन्तरः तत्र कस्य बोधः नास्ति. रथेन तरति इति अवयवार्थस्य बोधः नास्ति. शुश्रूषा इत्यस्य सेवा इत्यर्थः. तर्हि तत्र किं नास्ति, श्रोतुमिच्छा इति अर्थस्य बोधः नास्ति. सप्तवर्णः इत्यत्र वृक्षस्यैव प्रतीतिः. सप्तवर्णः इति वृक्षस्यैव प्रतीतिः. तत्र सप्तपर्णाः अस्मिन् सन्ति इत्यादिरीत्या अवयवार्थप्रतीतिः नास्ति. तत्रापि न सप्तवर्णः सप्तपर्णः इति वक्तव्यं. तादृश अवयवार्थप्रतीतिः तत्र नास्ति. कस्यचन वृक्षस्यैव प्रतीतिः. एवम् उक्तेषु उदाहरणेषु रथन्तरः शुश्रूषा सप्तवर्णः इत्यादिषु अवयवार्थप्रतीतिः न भवति. समुदायस्य प्रतीतिः एव भवति इत्यतः समासादि पञ्चस्वपि वृत्तिषु समुदाये एव शक्तिः स्वीकरणीयः इति. समासादि पञ्चसु वृत्तिषु विशिष्टे एव शक्तिः न तु अवयवे. रथन्तरं सप्तवर्णः शुश्रूषा इत्यादौ अवयवार्थ अनुभव अभावात्. अत एव भाष्ये व्यपेक्षापक्षम् उद्भाव्य अथैतस्मिन् व्यपेक्षायां सामर्थ्ये यो स वेगार्थीभावकृतो विशेषः सः वक्तव्यः इत्युक्तम्. अत्र किमपि वक्तव्यः. समासप्रकरणे तावत् प्रथमं तत्र समर्थपदविधिः इति सूत्रं. समर्थः पदविधिः. तदानीं संशयो जातः. समर्थपदविधिः इत्यनेन सामर्थ्यम् इति यत् समर्थपदविधिः इति सूत्रं पदसम्बन्धिविधिः समर्थाश्रितम् इति.
പദസംബന്ധി വിധിഃ സമർത്ഥാശ്രയം സ്യാത് ഇതി. തത്ര പദസംബന്ധി വിധിഃ സമർത്ഥാശ്രിതഃ തർഹി സാമർത്ഥ്യശബ്ദസ്യ അർത്ഥഃ പ്രഥമം ബോദ്ധവ്യഃ. അതഃ സാമർത്ഥ്യം നാമ കിം? സമർത്ഥശബ്ദസ്യ സമർത്ഥപദവിധിഃ ഇതി സൂത്രേ സമർത്ഥശബ്ദസ്യ അർത്ഥഃ കഃ? സാമർത്ഥ്യം നാമ അത്ര കിം ഇത്യാകാംക്ഷായാം വ്യപേക്ഷാ സാമർത്ഥ്യം ഏകാർത്ഥീഭാവോപി സാമർത്ഥ്യം. വ്യപേക്ഷാ സാമർത്ഥ്യം ഭവതി, ഏകാർത്ഥീഭാവോപി സാമർത്ഥ്യം ഭവതി. തത്ര കസ്യ ഗ്രഹണം? വ്യപേക്ഷായാ വാ ഗ്രഹണം ഏകാർത്ഥീഭാവസ്യ വാ ഗ്രഹണം ഇതി സംശയേ പൂർവമുക്തം. അസ്തു വ്യപേക്ഷായാ ഗ്രഹണം ഇതി വ്യപേക്ഷാ സാമർത്ഥ്യം ഇത്യുക്തം. തത്ര പ്രഥമം താവത് വ്യപേക്ഷാശബ്ദസ്യ യഃ അർത്ഥഃ ഏകാർത്ഥീഭാവമിത്യസ്യ കഃ അർത്ഥഃ ഇതി ചേത് തത്ര വ്യപേക്ഷാ നാമ സ്വാർത്ഥപര്യവസായിനാം പദാനാം ആകാംക്ഷാദിവശാത് പരസ്പരം അന്വയോ വ്യപേക്ഷ. സ്വാർത്ഥപര്യവസിതാനാം പദാനാം സ്വാർത്ഥേ പര്യവസിതാനാം പദാനാം രാജ്ഞഃ പുരുഷഃ ഇത്യുച്യത്തെ. തത്ര രാജ്ഞഃ ഇതി പദം സ്വാർത്ഥേ പര്യവസിതം. രാജ്ഞഃ രാജൻ ശബ്ദാത് ഷഷ്ഠി ഏകവചനം. തത്ര കശ്ചന അർത്ഥഃ വിദ്യത്തെ സ്വസ്വാമിഭാവാദ്യർത്ഥഃ വിദ്യത്തെ ഇതി സ്വാർത്ഥേ പര്യവസന്നം ഭവതി. പുരുഷശബ്ദസ്യാപി പ്രഥമ ഏകവചനം പുരുഷഃ ഇതി തത്ര സ്വാർത്ഥേ പര്യവസനം ഭവതി. ഏവം സ്വാർത്ഥപര്യവസന്ന സ്വാർത്ഥപര്യവസിതാനാം പദാനാം ആകാംക്ഷാദിവശാത് പരസ്പരം അന്വയഃ വ്യപേക്ഷ. ആകാംക്ഷാദിവശാത് പരസ്പരം അന്വയഃ. രാജ്ഞഃ ഇത്യുക്തൗ രാജ്ഞഃ കിം? രാജ്ഞഃ കഃ ഇത്യാകാംക്ഷ ജായते. ആകാംക്ഷ अस्माभिः पूर्वमेव उक्तं. तत्र गच्छति इत्युक्तौ कः इत्याकाङ्क्षा जायते. देवदत्तः रामः इत्यादयः तत्र अन्वेति. देवदत्तः इत्युक्तौ किं करोति इति आकाङ्क्षा जायते. गच्छति इति क्रिया तत्र युज्यते इत्यादिकम् उक्तं. तद्वत् अत्र अपि उच्यते, समासविषये अपि उच्यते. राज्ञः पुरुषः इत्युक्तौ राज्ञः इति शब्दमात्रश्रवणे राज्ञः इति राजन् शब्दस्य षष्ठी एकवचनम् इति ज्ञाने जाते राज्ञः किम् इति आकाङ्क्षा जायते. तत्र पुरुषशब्दस्य अन्वयः. पुरुषः इति शब्दस्य अर्थे ज्ञाते. पुरुषशब्दोऽपि स्वस्मिन् अर्थे वर्तते. तस्य अर्थस्य ज्ञाने सति कस्य पुरुषः, अस्य पुरुषस्य केन सम्बन्धः वर्तते इत्यादि आकाङ्क्षा जायते. तदानीं राज्ञः इत्यस्य अन्वयः. तथा च राजन् शब्दे आकाङ्क्षायां पुरुषशब्दस्य अन्वयः. पुरुषशब्दे कस्य पुरुषः इति आकाङ्क्षायां राजन् शब्दस्यापि अन्वयः इति परस्परं यः अन्वयः भवति सः व्यपेक्षा इत्युक्तं. स्वार्थपर्यवसन्नानां पदानां स्वार्थे वर्तमानानां स्वार्थे एव वर्तमानानां पदानां परस्परम् आकाङ्क्षावशात् यः अन्वयः सा व्यपेक्षा इत्युच्यते. सा व्यपेक्षा अस्तु अत्र सामर्थ्यम् इति प्रथमः पक्षः. अथ एकार्थीभावः कः इति चेत् यत्किञ्चित् पादजन्य पृथक् उपस्थितिविषयार्थकत्वेन लोके दृष्टानां शब्दानां विशिष्टविषयैक शक्त्या उपस्थितिजनकत्वम् एकार्थी भावः. यत्किञ्चित् पादजन्य पृथक् उपस्थिति विषयार्थकत्वेन लोके दृष्टानां पदानां यत्किञ्चित् पदजन्यं राज्ञः पुरुषः इत्यादिरूपेण यत्किञ्चित् पदं
താദൃശ പദജന്യം യത്കിഞ്ചിത് പദജന്യ പൃഥകുപസ്ഥിതി. പൃഥകുപസ്ഥിതി രാജൻ ശബ്ദസ്യ പൃഥകുപസ്ഥിതി. രാജ്ഞഃ പുരുഷः ഇത്യത്ര രാജ്ഞः इति पदं वर्तते. राज्ञः पत्नी इत्यत्र राज्ञः इति पदं वर्तते. राज्ञः इत्येतद् राजा, तत्र राजा राजानम् इत्यादिरूपेण पृथक् वर्तते. एवं यत्किञ्चित् पदं तज्जन्यः अर्थः, तत्र अर्थः पृथक् पृथक् रूपेण वर्तते. यत्किञ्चित् पदजन्य पृथगुपस्थिति विषयार्थकत्वेन, पृथक् उपस्थिति विषयार्थकत्वेन पृथक् पृथक् उपस्थितिः वर्तते. राजन् शब्दात् पृथक् पृथक् प्रत्ययानां योगः भवति. तथा च तज्जन्य प्रत्ययस्यापि तज्जन्य अर्थबोधस्यापि पृथक्त्वं भवति. एवम् एतादृश पृथक् अर्थोपस्थितेः पदजन्य पृथक् उपस्थिति विषयार्थकत्वेन, उपस्थिति विषयार्थकत्वेन लोके दृष्टानां शब्दानां लोके एवं यथार्थः भवति. राज्ञः इति पदं प्रयुज्यते. राज्ञः इति पदप्रयोगात् तत्र किञ्चिदर्थः जायते इति लोके प्रसिद्धः. एवं लोके दृष्टानां शब्दानां विशिष्टविषयैक शक्यत्वेन, विशिष्टविषय शब्दानां सर्वेषां पृथक् पृथक् शक्तिः वर्तते, पृथक् पृथक् अर्थबोधकत्वं वर्तते. किन्तु वैशिष्ट्येन तेषां युगपद विशिष्टविषय ऐक्यं, विशिष्टविषय शक्त्या, विशिष्टशक्त्या द्वयोरपि युगपद समुदायत्वेन रूपेण शक्त्या उपस्थितिजनकत्वम् अर्थबोधकत्वं लोके पृथक् पृथक् शब्दप्रयोगेण पृथक् पृथक् अर्थस्य बोधः जायते. सर्वेषां शब्दानां स्वस्व अर्थबोधकत्वं वर्तते. अतः लोके तेषां प्रयोगे स्वस्व शब्दैः स्वस्व अर्थानां बोधकः भवति. पृथक् पृथक् भिन्न भिन्न अर्थानां बोधकः भवति. परन्तु समुदायशक्त्या एकशक्त्या पृथक् पृथक् उपस्थितानामपि पदानां समुदायशक्त्या एकशक्त्या एकस्यैव अर्थस्य उपस्थापकत्वं, तत्र उपस्थापकत्वं तदेव एकार्थीभावः इत्युच्यते. एकार्थीभावः अनेकार्थः एकार्थः भवति इति एकार्थीभावः इति क्षिप्रत्ययान्तं भवति इदं रूपम्. अनेकार्थः एकार्थः भवति इति एकार्थीभावः इति क्षिप्रत्ययान्तम्. तथा च समुदाये शक्तिग्रहणात् पूर्वं तत्र किं वर्तते, तत्र अनेकार्थत्वं वर्तते, एकार्थत्वं न भवति, अनेकार्थत्वं वर्तते. तत्तद् शब्दानां भिन्न भिन्न अर्थत्वं वर्तते. तद् एकार्थीभावेतु एकैव शक्तिः, तस्मात् एकैव शक्तिः भवति. राजसम्बन्धि पुरुष इत्येव राज्ञपुरुषः, राजपुरुषः इति समुदायस्य अर्थः. राज्ञः पुरुषः इति विग्रहे तु राजन् शब्दस्य अर्थः विद्यते, पुरुषशब्दस्यापि अर्थः विद्यते. राजपुरुषः इति समुदायात् तु राजसम्बन्धि पुरुषः इति विशिष्टार्थस्यैव प्रतीतिः. विशिष्टे शक्तिकल्पनात् विशिष्टार्थस्यैव प्रतीतिः भवति, विशिष्टार्थस्यैव बोधः भवति. अत एव परार्थाभिधानं वृत्तिः इति पूर्वमेव उक्तं. परार्थाभिधानं वृत्तिः, परस्य अर्थस्य अभिधानं. विग्रहवाक्ये यद् यः पृथक् पृथक् विद्यमानः अर्थः ततो भिन्नस्य अर्थस्य बोधः समुदायशक्त्या भिन्नस्य अर्थस्य बोधः इति.
तथा च एकार्थीभावो नाम यत्किञ्चित् पदजन्य पृथगुपस्थितिविषयार्थकत्वेन लोके दृष्टानां शब्दानां विशिष्टविषयैकशक्त्या उपस्थितिजनकत्वम् इत्युक्तम्। तयोः मिथः तत्र तथा च समर्थपदविधिः इति सूत्रं वर्तते। तदस्माभिरुच्यते समर्थपदविधिः इति सूत्रं समासप्रकरणस्य आरम्भे एव समर्थपदविधिः इति सूत्रं वर्तते। तत्र सामर्थ्यशब्देन व्यपेक्षायाः ग्रहणं वा एकार्थीभावस्य ग्रहणं वा, एकार्थीभावो वा अत्र गृह्यते व्यपेक्षा वा गृह्यते इति संशये प्रथमम् एकार्थीभावः अस्तु इति पक्षः आश्रितः। तस्मिन् पक्षे दोषप्रदर्शनपूर्वकं भाष्यम् अत्र उच्यते। समासः अत एव एवं समुदाये शक्तिस्वीकारादेव, अत एव इत्यस्य समुदाये शक्तिस्वीकारादेव भाष्ये व्यपेक्षापक्षम् उद्भाव्य व्यपेक्षापक्षम् अस्तु इति व्यपेक्षापक्षम् उद्भाव्य व्यपेक्षापक्षं स्वीकृत्य व्यपेक्षापक्षम् उद्भाव्य अथ भाष्यवाक्यं भवति। अथ एतस्मिन् व्यपेक्षायां यदि व्यपेक्षापक्षः स्वीक्रियते तर्हि तस्मिन् व्यपेक्षापक्षे अस्मिन् व्यपेक्षायां सामर्थ्यं व्यपेक्षा अस्मिन् व्यपेक्षायां सामर्थ्यशब्देन व्यपेक्षा यदि स्वीक्रियते तर्हि इत्यर्थः। सामर्थ्यशब्देन व्यपेक्षा यदि स्वीक्रियते तर्हि सामर्थ्ये योऽसौ एकार्थीभावकृतो विशेषः, एकार्थीभावकृतः यः विशेषः सः वक्तव्यः स्यात्। तत्र आवर्तनं स्यात्। तदानीम् एकार्थीभावः विशेषः कः इति ज्ञातुं शक्यते। इदानीं वाक्यस्य अर्थः एव उच्यते। यदि व्यपेक्षा स्वीक्रियते सामर्थ्यशब्देन यदि व्यपेक्षा स्वीक्रियते तर्हि तत्र योऽसौ एकार्थीभावकृतो विशेषः, एकार्थीभावकृताः विशेषाः तत्र वर्तन्ते। तेषां प्रत्येकं वचनं स्यात्, प्रत्येकं वक्तव्यं स्यात्। तथा च एकार्थीभावः स्वीक्रियते। एकार्थीभावे स्वीकृते केचन विशेषाः वर्तन्ते, ते वक्ष्यन्ते एव। अन्यत्र तु व्यपेक्षा स्वीक्रियते। व्यपेक्षायां स्वीकृतायां दोषः उच्यते। एकार्थीभावस्वीकारे ये गुणाः भवन्ति, ये विशेषाः भवन्ति, ते विशेषाः व्यपेक्षायां न स्युः। अतः तेषां प्रत्येकं ग्रहणं वक्तव्यं, प्रत्येकं ग्रहणम् आवश्यकं स्यात्, प्रत्येकं वक्तव्यत्वं स्यात्, प्रत्येकं वाच्यत्वं स्यात् इति व्यपेक्षापक्षे दोषः उच्यते। अत एव भाष्ये व्यपेक्षापक्षमुद्भाव्य अथ एतस्मिन् व्यपेक्षायां सामर्थ्ये योऽसौ एकार्थीभावकृतो विशेषः स वक्तव्यः स्यात्, वक्तव्यः स्यात्, विशिष्य वक्तव्यः स्यात्, प्रत्येकं वाच्यः स्यात् इत्युक्तम्। धवखदिरौ निष्कौशाम्बिः गोरथः घृतघटः गुडधानाः केशचूडः सुवर्णालङ्कारः द्विदशाः सप्तवर्णः इत्यादौ साहित्य क्रान्त युक्त पूर्ण मिश्र संघात विकार सुच्च प्रत्ययलोभः वीप्सा इत्याद्यर्थाः वाचनिकाः वाच्याः, वाचनिकाः वाच्याः प्रत्येकं वाच्याः स्युः, वचनरूपेण वाच्याः स्युः, न तु समासेन सिद्ध्यति। अतः वचनरूपेण प्रत्येकं वाच्याः स्युः इति भाष्याशयः। तत्र प्रथमं
धवखदिरौ धवखदिरौ छिन्दी इत्युच्यते। तत्र द्वन्द्वसमासः धवश्च खदिरश्च धवखदिरौ इति। तत्र धवस्य खदिरस्य च साहित्यद्योतनाय समूहत्वं साहित्यं सहितयोः भावः साहित्यं तादृश साहित्यबोधनाय चकारः प्रयुज्यते। धवश्च खदिरश्च इति विग्रहवाक्ये छेदनक्रियायां धवस्य खदिरस्य च साहित्यबोधनाय चकारः कुत्र प्रयुज्यते? विग्रहवाक्ये प्रयुज्यते धवश्च खदिरश्च इति। तादृश चकारस्य समासेऽपि प्रयोगः स्यात्। धवश्च खदिरश्च धवश्च खदिरश्च इति चकारः समासेऽपि स्यात्। तद् मा भूदिति सः न वक्तव्यः, समासे न भवति इति प्रत्येकं वक्तव्यं स्यात्। धवखदिरौ निष्कौश आदादा उच्यते अत्र साहित्य इति। धवश्च खदिरश्च इत्यत्र साहित्यम्, अत्र क्रमेण अन्वयो वक्तव्यः। धवश्च धवखदिरौ इत्यत्र साहित्यं, निष्कौशाम्बिः इत्यत्र क्रान्त अर्थत्वं, गोरथः इत्यत्र युक्तार्थत्वं, घृतखडः इत्यत्र पूर्णार्थत्वं, गुडधानः इत्यत्र मिश्रार्थत्वं, सुवर्णालङ्कारः इत्यत्र विकारार्थत्वं, द्विदशाः इत्यत्र सुच लोभः इत्यादिकं प्रत्येकं वक्तव्यं स्यात् इति उच्यते। धवश्च खदिरश्च इति विग्रहवाक्ये चकारः श्रूयते। धवखदिरौ इति समासे तु चकारः न श्रूयते। कुत्र गतः सः चकारः? सः लुप्तः इति वक्तव्यं स्यात्। वस्तुतः न लुप्तः, सः लुप्तः इति वक्तव्यं स्यात्। कस्मिन् पक्षे? व्यपेक्षावादी पक्षे इति। धवश्च खदिरश्च धवखदिरौ इत्युच्यते। तत्र धवश्च खदिरश्च इति विग्रहवाक्ये तयोः साहित्यद्योतनाय चकारः प्रयुज्यते। समासे तु चकारो न दृश्यते। धवखदिरौ इत्येव रूपं। तत्र चकारः कुत्र गतः इति प्रश्ने चकारो लुप्तः इति प्रत्येकं वक्तव्यं स्यात् इति। एकार्थीभावस्वीकारे तु एवं न प्रत्येकं वक्तव्यः स्यात्। समासस्य एष स्वभावः। एकार्थीभावः समासस्य स्वभावः। तत्र विग्रहवाक्ये विद्यमानस्य चकारः इत्यादीनां प्रयोगः कुत्र न भवति? समासे न भवति। धवश्च खदिरश्च इति समुदायात् पृथक् एकस्य अर्थस्य प्रतीतिः। धवखदिरौ इत्यस्य प्रतीतिः। तादृशज्ञाने चकारः नास्ति। चकारस्य अभावात् धवखदिरौ इत्येव रूपम् इति एकार्थीभावस्वीकारे सिद्ध्यति इति। एवं निष्कौशाम्बिः निष्क्रान्तः कौशाम्ब्याः निष्कौशाम्बिः निष्क्रान्तः कौशाम्ब्याः निष्कौशाम्बिः। तत्र निष्क्रान्तार्थबोधनाय निर इति निष्क्रान्तः कौशाम्ब्याः इति बोधनाय निष्क्रान्तशब्दः। निष्क्रान्तशब्दः विग्रहवाक्ये श्रूयते। निष्कौशाम्बिः इति निर इति अव्ययमेव तत्र समासे प्रयुज्यते। निष्क्रान्तार्थत्वं वर्तते। निर इति अव्ययस्य निष्क्रान्तार्थत्वं वर्तते। निष्क्रान्त इति शब्द एव विग्रहवाक्ये श्रूयते। समासे तु निष्क्रान्तशब्दस्य स्थाने निर इति अव्ययेव प्रयुज्यते। तत्र कुतः निष्क्रान्तशब्दः न समासे श्रूयते इति वक्तव्यं स्यात् व्यपेक्षावादिनः मते इति। निष्कौशाम्बिः गोरथः गोयुक्तः रथः गोरथः।
तत्र गोयुक्तः रथः इति विग्रहवाक्यं, गोरथः इति समासः, तत्र युक्तशब्दः नास्ति। गोरथः घृतखडः, घृतपूर्णः खडः, घृतखडः इति विग्रहः। घृतखडः इति समासे पूर्णशब्दः न श्रूयते। गुडधानाः, गुडसम्मिश्राः धानाः गुडधानाः, तत्र सम्मिश्रग्रहणं समासेन वृत्तौ न श्रूयते। केशचूडः, केशानां समुदायः, केशचूडः, तत्र समुदायशब्दः न श्रूयते। सङ्घातः, सुवर्णालङ्कारः, सुवर्णविकारः अलङ्कारः, सुवर्णालङ्कारः, तत्र विकारशब्दः न श्रूयते। सुच् प्रत्यय लोपः, सुच् प्रत्यय लोपः कुत्र? द्विदशाः, द्व्यधिका दशा द्विदश, द्व्यधिका दश द्विदश इति संख्यायाः सुच् प्रत्ययः, संख्याबोधनाय सुच् प्रत्ययः, स तस्य सुच् प्रत्ययस्य लोपः। सुच् प्रत्ययः कुत्र न दृश्यते? तत्र कृत्वसुच्, सुच् इति च प्रत्ययौ, तद् तत्र समासेन श्रूयते। तत्र सर्वत्र एकमपि वर्तते, सुच् प्रत्यये लोपः। वीप्सार्थश्च, वीप्सार्थश्च सप्तपर्णः इति उच्यते। तत्र कथं विग्रहः? सप्त सप्तपर्णाः, सप्तपर्णः इति। सप्तपर्णो नाम वृक्षः। तत्र न केवलं सप्तवर्णः, बहवः पर्णाः वर्तन्ते। तथा च सप्तवर्ण इत्यस्य अर्थः एकस्मिन्नपि पर्णे सप्तपर्णाः भवन्ति। एकस्मिन्नेव पर्णे सप्तपर्णाः भवन्ति, अतः सप्त सप्तपर्णाः इति वीप्सा तत्र वर्तते। तदपि सप्तपर्णः इति वृक्षे इति समासे तु सप्तपर्णः इत्येव श्रूयते, तत्रापि लोपः वक्तव्यः इति। एवं च भाष्यकारेण इदमुक्तं भवति। अस्माभिः अत्र एकार्थीभावः स्वीक्रियते। एकार्थीभावे स्वीकृते तस्य विशेषाः भवन्ति। उक्तं सर्वं साहित्याद्योतनाय किं न प्रयुज्यते? चकारः प्रयुज्यते। गोयुक्तः इत्यत्र युक्त इति न प्रयुज्यते। सप्तसप्तवर्णः इत्यत्र वीप्सा द्विवारं सप्तशब्दः न प्रयुज्यते इति। अत्र यद्यद् उक्तं तत्सर्वं तत्र सह विवक्षायाम् अर्थात् एकार्थीभावे स्वभावतः सम्भवति। समासस्य एकार्थीभावत्वात् स्वभावतः सम्भवति। यदि व्यपेक्षारूपं सामर्थ्यं स्वीक्रियते तर्हि तत्तद् सर्वं प्रत्येकं वक्तव्यं स्यात्, वाचनिकं स्यात्, वचनरूपेण प्रत्येकं वक्तव्यं स्यात् इति दोषः इति। एतत् सर्वं किमर्थम् उक्तं? समासादि पञ्चसु विशिष्टे एव शक्तिः इत्युक्तत्वात्, विशिष्टे एव शक्तिः, विशिष्टे एव शक्तिः इत्युक्तत्वात् अत्र एकार्थीभावः। अतः एकार्थीभावः इति उक्तम्। एकार्थः पूर्वं न आसीत्, अत्र तु अनेकार्थः एकार्थः भवति इति एकार्थीभावः उच्यते। अतः एतादृशाः विशेषाः तत्र समुदाये शक्तिग्रहणात् एकार्थीभावस्य विद्यमानत्वात् स्वभावतः भवति। तत्र लोपादिकं न वक्तव्यं। व्यपेक्षायां स्वीकृतायां तु लोपादिकं वक्तव्यं स्यादिति दोषः भाष्यकारेण उक्तः। अथ यत्तु व्यपेक्षावादिनो नैयायिकमीमांसाकादयः न समासे शक्तिः राजपुरुष इत्यादौ राजपदादेः सम्बन्धिनी लक्षणेव राजसम्बन्ध्य अभिन्नपुरुषः इति बोधात्। अत एव राज्ञः पदार्थैकदेशत्वात् न तत्र ऋद्धस्य इत्यादि विशेषण अन्वयः। पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इत्युक्तेः।
സവിശേഷാണാം വൃത്തിർന വൃത്തസ്യ ച വിശേഷണയോഗോ ന ഇത്യുക്തശ്ച. നവ ഘനശ്യാമഃ നിഷ്കൗശാംബിഃ ഘോരഥഃ ഇത്യാദൗ ഇവാദി പ്രയോഗ ആപത്തിഃ ലക്ഷണയൈവ ഉക്താർത്ഥതയാ ഉക്താർത്ഥാനാം അപ്രയോഗഃ ഇതി ന്യായേന ഇവാദീനാം അപ്രയോഗാത്. നാഭി വിഭാഷ ഇതി സൂത്രസ്യ ആവശ്യകത രാജസംബന്ധ്യ അഭിന്ന ഇതി ബുബോധയിഷായാം സമാസസ്യ രാജസംബന്ധവാൻ ഇതി ബുബോധയിഷായാം വിഗ്രഹസ്യ ച പ്രയോഗ നിയമസംഭവാത്. നാഭി ശക്തി പങ്കജശബ്ദവത് ഇതി പങ്കജശബ്ദപ്രതിദ്വന്ദ്വിതയാ ശക്തിസാധിക തത്ര അവയവശക്തിം അജാനതോപി തതോ ബോധാത് ന ച ശക്തി അഗ്രഹേ ലക്ഷണയാ തസ്മാത് വിശിഷ്ടാർത്ഥപ്രത്യയഃ സംഭവതി. അതയവ രാജപദാദിശക്തി അഗ്രഹേ രാജപുരുഷ ഇത്യാദിഷു ന ബോധഃ. അഥ നൈയായികാനാം മതം ഉച്യത്തെ. നൈയായികാനാം മീമാംസകാനാം ച മതേ വിശിഷ്ടേ ശക്തി നാസ്തി. സമാസാദൗ വിശിഷ്ടശക്തി നാസ്തി സമുദായശക്തി നാസ്തി. യത്തു വ്യപേക്ഷാവാദിനഃ നൈയായികാഃ മീമാംസകാശ്ച വ്യപേക്ഷാവാദിനഃ തേഷാം മതേ സമാസേ ന ശക്തി. സമാസേ ശക്തി സമുദായേ ശക്തി തൈഃ ന സ്വീക്രിയത്തെ. एवं चेत् समुदाये शक्तिः न स्वीक्रियते तर्हि राजपुरुष इति समुदायात् कथं राजसम्बन्धिपुरुषः इत्यर्थस्य ज्ञानं भवति इति चेत् समुदाये शक्तिः न स्वीक्रियते व्यपेक्षया परस्परम् आकाङ्क्ष व्यपेक्षा तत्र वक्तव्यं व्यपेक्षावादिनः ते व्यपेक्षावादिनः भवन्ति. अतः समुदायशक्तिः न स्वीक्रियते. अपि तु राज्ञः इति श्रुते किम् इति आकाङ्क्षायां पुरुषस्य अन्वयः, पुरुषः इति श्रुते कस्य इति आकाङ्क्षायां राज्ञः इत्यस्य अन्वयः. एवं च आकाङ्क्षादिवशात् तत्र परस्पर अन्वयः, आकाङ्क्षावशात् तत्र परस्पर अन्वयः भवति. परन्तु राजसम्बन्धिपुरुषः इत्यर्थस्य बोधो न स्यात्. राजसम्बन्धिपुरुषः इत्यर्थस्य बोधः न स्यात्. अतः वैयाकरणैः पृच्छ्यते यदि समुदायशक्तिः न स्वीक्रियते तर्हि राजपुरुष इति समुदाये शक्तिः नास्ति तर्हि राजसम्बन्धिपुरुषः इत्यर्थस्य बोधः कथं जायते. यद्यपि व्यपेक्षया परस्परम् अन्वयो भवति तथापि राजसम्बन्धिपुरुषः इति एक अर्थस्य बोधः कथं जायते इति चेत् तत्र नैयायिकैः उच्यते राजपुरुष इत्यादौ राजपदादेः सम्बन्धिनि लक्षणैव लक्षणयैव राजसम्बन्ध्याभिन्नः पुरुषः इति बोधात्. राजपदादौ अत्र राजपदे राज्ञः पुरुषः इत्यत्र राजपदे एव अथवा राजपदस्य एव राजसम्बन्धी इत्यर्थे लक्षणः स्वीक्रियते. राजपदस्यैव राजसम्बन्धी इत्यर्थे लक्षणः स्वीक्रियते. लक्षणया च तथा च कीदृशार्थः सिद्ध्यति. राज्ञः इत्यस्य राजसम्बन्धी इत्यर्थः. राजसम्बन्धी पुरुषः अभेदान्वयात् राजसम्बन्ध्यभिन्नः पुरुषः इत्यर्थः सिद्ध्यति. राजन् शब्दस्यैव राजसम्बन्धी इत्यर्थे लक्षणः स्वीक्रियते. राजसम्बन्ध्यभिन्नः पुरुषः इति अर्थबोधश्च जायते. अतः समुदाये शक्तिग्रहः न आवश्यकः, एकार्थीभावो न आवश्यकः.
समासस्य समुदायशक्तिः न स्वीकर्तव्यः इति। किञ्च तत्र लक्षणस्वीकारे प्रयोजनान्तरमपि वर्तते इति नैयायिकैः उच्यते। अत एव राज्ञः पदार्थैकदेशत्वात् तत्र न ऋद्धस्य इत्यादि विशेषाणाम् अन्वयः इदं प्रयोजनं। राज्ञः पुरुषः इत्यत्र राजन् शब्दे एव राजसम्बन्धी इत्यर्थे लक्षणा स्वीक्रियते। तथा च लक्षणया राजन् शब्दस्य राजसम्बन्धी इत्यर्थः। तथा च राजन् शब्दः तत्र पदार्थ एकदेशः। राजन् शब्दस्यैव लक्षणया राजसम्बन्धी इत्यर्थस्वीकारात् तत्र राजसम्बन्धी इत्येव पदं। तत्र राजन् शब्दः पदार्थ एकदेशः, राजसम्बन्धी इत्येव पदार्थः। राजन् शब्दः तत्र पदार्थ एकदेशः। अतः तत्र ऋद्धस्य राज्ञः पुरुषः इत्यादिरीत्या किं न भवति, ऋद्धस्य इत्यादि विशेषणान्वयः न भवति। समुदायः तत्र राजसम्बन्धी इत्यस्यैव पदार्थत्वात् राज्ञः इत्यस्य पदार्थ एकदेशत्वात् तस्मिन् एकदेशे कस्य अन्वयो न भवति, ऋद्धस्य इत्यादीनाम् अन्वयो न भवति। पदार्थः पदार्थेन अन्वयति न तु पदार्थ एकदेशेन इत्युक्तत्वात् ऋद्धस्य इत्यादीनां तत्र पदार्थ एकदेशे राज्ञः अन्वयः न भवति इति प्रयोजनमपि वर्तते। कस्य प्रयोजनं? लक्षणस्वीकारस्य प्रयोजनमपि वर्तते इति। अत एव राज्ञः पदार्थ एकदेशत्वान्न तत्र ऋद्धस्य इत्यादि विशेषण अन्वयः। पदार्थः पदार्थेन अन्वयति न तु पदार्थ एकदेशेन इत्युक्तेः। सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोगो न इत्युक्तश्च। पदार्थः पदार्थेन अन्वयति न तु पदार्थ एकदेशेन इति एकः नियमः उक्तः। अपरः नियमः उच्यते किं? सविशेषणानां वृत्तिर्न। सविशेषणानां वृत्तिर्न। प्रथमं विशेषणयोगः भवति। ऋद्धस्य राज्ञः पुरुषः इति ऋद्धस्य इति राज्ञः विशेषणम्। एवं विशेषणविशिष्टस्य राज्ञः इत्यस्य पुरुषशब्देन वृत्तिः न भवति, समासो न भवति। तस्य अर्थः सविशेषणानां वृत्तिर्न। सविशेषणानां विशेषणसहितानां वृत्तिः न भवति, समासः अत्र न भवति। एवञ्च समासात् पूर्वं यदि राज्ञः इत्यनेन ऋद्धस्य इत्यस्य विशेषणत्वं तर्हि ऋद्धस्य राज्ञः पुरुषः इति विग्रहस्वीकारे तत्र समासो न भवति। एवं तर्हि राज्ञः पुरुषः राजपुरुषः इत्यनन्तरं ऋद्धराजपुरुषः इत्यादिरीत्या ऋद्धस्य इत्यस्य अन्वयः अस्तु। विशेषणयुक्तस्य समासो न भवति, वृत्तिः न भवति इत्युच्यते। एवं तर्हि समासानन्तरं किमस्तु? विशेषणस्य योगः अस्तु। राज्ञः पुरुषः राजपुरुषः इति समासानन्तरं वृत्त्यनन्तरं तत्र किमस्तु? ऋद्धस्य इति राज्ञी विशेषणम् अस्तु इति चेत् तदपि न सम्भवति। वृत्तस्य वृत्त्यनन्तरं विशेषणयोगो न। वृत्तौ जातायां समासे जाते पुनः तत्र अवयवे विशेषणयोगः न भवति। एवम् उभयधापि विशेषणसहितस्य वृत्तिः न भवति, वृत्तस्य विशेषणयोगो न भवति इत्युभयधापि राज्ञः पुरुषः इत्यादौ ऋद्धस्य राज्ञः पुरुषः इति विग्रहस्वीकारे विशेषणस्वीकारे समासो न भवति। एतत् सर्वं कस्य प्रयोजनमिति नैयायिकैः उच्यते? लक्षणस्वीकारस्य प्रयोजनम् इति उच्यते। लक्षणस्वीकारस्य प्रयोजनं भवति।
ലക്ഷണസ്വീകാരാദേവ വിശേഷണയോഗः न भवति इति। एवञ्च अतएव राज्ञः पदार्थैकदेशत्वात् न तत्र ऋद्धस्य इत्यादि विशेषणयोगः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इत्युक्तेः सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोगो न इत्युक्तेश्च। अनन्तरविषयः एवम्।